सुधन्वाकण्डपरसर् दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृव्यासो वासस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं पेषजम्बिष संन्यासकृत्समसान्तो निष्ठा शान्तिपरायणं शुभाङ्गस्सान्तिदस्रष्टा कुमुदः कुवलेशयः को हिदो गोपधिर्गुप्ता वृषपाशो वृषप्रियः अनिवर्द्धीनिवृत्तात्मा संक्षेप्तः क्षेमकृच्छिवः श्रीवत्सवर्षा श्रीवासस् श्रीपति श्रीमदाम्बरः श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरः श्रीधर श्रेयस् श्री श्रीमान् लोकत्रयाश्रयः स्वशस्वङ्गस्सदानन्दो नन्दिर्ज्यो दीर्घणेश्वरः विदिदात्मा विधेयात्मा सत्कीर्तिच्छिन्नसञ्चयः उदीर्ण सर्वदशुरणीशश्वत स्थिरः पूषयो पूषणो बूदि रसोगसोगनाशनः अक्षिष्मानक्षिदकुम्भो विशुद्धात्मा विशोदनः अनिरुद्धो नोमिद प्रत्युम्नोमिदविक्रमः कालनेमी निघा संहृशूरसूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिका हरिः कामदेव कामबाल कामि कान्द कृदागमः अनिर्देश्य वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्महृद्ब्रह्म ब्रह्मब्रह्मविवर्तनः ब्रह्मविद्ब्रह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजामहोरगः महाकृतिर्महायज्मा महायज्ञो महा महा महाहविः ಸ್ತವ್ಯಸ್ತವ ಪ್ರಿಯೋತ್ರ ಸ್ಥೋದನ ಪ್ರಿಯ ಪೂರ್ಣಪೂರೈದುಣ್ಯ ಪುಣ್ಯಕೀರ್ತಿರನಾಮಯ ಮನೋವಜಸ್ತಿಗರೋ ವಸುರೆದುಪ್ರದ ವಸುಪ್ರದೊ ವಾಸು ದೇವೋ ವಸೂವಸುಮವಿ ಸತ್ಕದಿ ಸತ್ಕೃದ ಸತ್ತ ಸತ್ಪುರಿ ಸತ್ಪರಾಯಣಗೂರಸೇನೋ ಯದ್ರೇಷ್ಟ ಸನ್ಿವಾಸುನಃ ಭೂಧಾಸೋ ವಾು ದೇವ ಸರ್ವಾಳಯೋ ನಲಗ ದರ್ಭಹ ದರ್ಬದೃಪ್ತ ಧುರ್ಧರೋ ಪ್ರಜಾಪ್ರಾಜಿ ವಿಶ್ವಮೂರ್ತಿಹಾವೀತಿರ್ ದೀಪ್ತಮೂರ್ತಿರಮೂರ್ತಿಮೇಕಮೂರ್ತಿರವ್ಯಕ್ತಮೂರ್ತಿ ಸದಾನೇಗೋನೈಕಿ यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनादो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गनाङ्गदी वीरगाविषमशून्यो घृदासीरसलसल अमानीमानदो मान्यो लोगस्वामी त्रिलोकतृ सुमेधामेधजोदन्यसत्यमेधादरादरः